ये वयं न मया बहिष्टसंसारो दृष्टः तेन किञ्चित् श्रोतुमिच्छामि आर्य। श्रूयताम्। दृश्यतामत्र चित्रे वेदस्याङ्गषट्केन प्रादुर्भूतानि इमानि राज्यानि। इदं रक्तपिपीलिकराज्यं वेदस्य छन्दश्शास्त्रे शिक्षाशास्त्रे च प्रवीणाः सर्वे। इत्युक्ते वयं तन्नीलपिपीलिकराज्यं वेदस्य व्याकरणनिरुक्तयोः प्रवीणाः वैयाकरणनिरुक्तज्ञानां राज्यम् अदो हरितपिपीलिकराज्यं शेषयो ज्योतिःकल्पयोः प्रवीणानाम्। संशयमिदं रोचकं, किन्तु कथं? युवराजः पुनश्च केन प्रतिगृह्यताम्? राम राम राम। नयतः परं गन्तुमर्हसि। जलत्वमपि द्रक्ष्यसि कथं न्यायोच्चायते। यदार्यो भणति पिपीलिकराज्यस्य श्रीपञ्च महाराजाधिराजः कीटेन्द्रोढौकते। आसनस्थोऽहं न्यायव्यवहारस्तर्कैः शास्त्रैरपि वा विधेयः। ततोऽधुना प्रारभ्यतामद्यतनो विषयः पक्षयोरुभयोरेव समानाधिकारो। राजन्, दोषिणा विसर्गस्य हकारं कृत्वा अशुद्धोच्चारणं विहितं। यदि जानतोपि अकृत्यकार्यं यत्कृतं तस्य कृते कीटस्मृतेः पञ्चमश्लोकेनैष मृत्युना दण्ड्येत। यद्गच्छति साद्विदं न कुर्यात् विकृतिं कीटो जानतः संस्कृताङ्गिरं। मृत्युना स तु दण्ड्येत राजा विज्ञानस्वीकृते।